ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ओं महालक्ष्मी नमस्ताः महालक्ष्म्याय नमः ओं श्रीं ह्रीं श्रीं कमले